श्रीमात्रे नमः। उमासहस्रं त्रिंशस्तबकः। कृतेन सा निसर्गतोद्धृतेन नित्यमानने स्थितेन शीतशैलजास्मितेन शं तनोतु मे। प्रतिक्षणं विनश्वरा नये विसृज्य गोचरान् समर्चयेश्वरी मनो विविच्य विश्वसायिनीम्। विशुद्धदर्पणेन वा विधारिते हृदाम्ब मे अयि प्रयच्छ सन्निधिं निजे वपुष्यगात्मजे। पुरस्य मध्यमाश्रितं स्थितं यदस्ति पङ्कजम् अजाण्डमूल्यमस्तु ते सुरार्चिते तदासनम्। अखण्डधारया द्रवन्नवेन्दुशेखरप्रिये मदीयभक्तिजीवनं दधातु तेऽम्ब पाद्यताम्। विवासनौघमानसप्रसादतोयमम्ब मे समस्तराज्ञिहस्तयोरनर्घ्यमर्घ्यमस्तु ते। महेन्द्रयोनिचित्तनाद्भवन् भवस्य वल्लभे महारसोरसस्त्वया निपीयतां विशुद्धये। सहस्रपत्रपङ्कजद्रवत्सुधाजलेन सा सहस्रपत्रलोचना पिनाकिनोऽभिषिच्यते। ममार्जितं यदीन्द्रियैः सुखं सुगात्रिपञ्चभिः तदम्ब तुभ्यमर्पितं सुधाख्यपञ्चकायताम्। वसिष्ठगोत्रजन्मना द्विजेन निर्मितं शिवे इदं शरीरमेव मे तवास्तु दिव्यमंशुकम्। विचित्रसूक्ष्मतन्तुभृन्ममेयमात्मनाडिका सुखप्रबोधविग्रहे मखोपवीतमस्तु ते। महद्विचिन्वतो मम स्वकीयतत्त्ववित्तिजम् इदं तु चित्तसौरभं शिवे तवास्तु चन्दनम्। महेशनारिनिःश्वसस्तधायमुच्छ्वसस्तदा तवानिशं समर्चको ममास्तु जीवमारुतः। विपाककालपावकप्रदीप्तपुण्यगुग्गुलुः सुवासनाख्यधूमभृद्भवद्वयं ममाम्बते। गुहावतारमौनिनामैश्वरी प्रदीपिता इयं प्रबोधदीपिका प्रमोददायिकास्तु ते। इमा मयि प्रियात् प्रियां महारसामहं कृतिं निवेदयामि भुज्यतामियं त्वया निरामये। सरस्वती सुधायते मनो दधाति पूगतां हृदेव पत्रमम्बिके त्रयं समेत्य तेऽर्प्यते। विनीलतो यदान्तरे विराजमानविग्रह निजा विभूतिरस्तु ते तटिल्लता प्रकाशिका। स्वरोऽयमन्तरम्बिके द्विरेफवत्स्वरस्तदा ममाभिमन्त्र्यदीसुमं ददाति देवि तेऽङ्घ्रये। तवार्चनं निरन्तरं यतो विधातुमस्म्यहं न विश्वनाथपत्नि ते विसर्जनं विधीयते। वियोग इन्दुधारिणा न चेह विश्वनायिके मदम्बस्तोत्रराजते तटिल्लता शिखान्तरे। इदं शरीरमेककं विभाव्य नव्यमन्दिरं विहारमत्र सेश्वरा भवानि कर्तुमर्हसि। जडेष्विवालसेष्विवा प्रयोजनं न निद्रया विहर्तुमेव याच्यसे हृदीश सद्मराज्ञि मे। अयं तवाङ्घ्रिमस्तुतश्रितो मनुष्यविग्रहं तनूजवेश्मसौष्ठवं मृडानि पश्य कीदृशं। गणेशितुर्महाकवेरसौप्रमाणिकावली मनोऽम्बुजे महेश्वरि प्रपूजनेषु शब्द्यताम्। इदं श्री भगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे त्रिंशस्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। जय कामाक्षि। ॐ श्रीमात्रे नमः।